प्रथमः इव प्रक्रान्तायाः हृदयम् आह्लादयति यतो विशेषेण तथैव तत् सङ्गृहीतोऽपि पृथग्गणितोऽसौ रसस्य अङ्गभूतेनैव भावाभासः इत्येतत्। भावाभासः तदङ्गभूतत्वेनैव सर्वम्। पुनः चित्तवृत्तेः प्रक्रान्तायाः चित्तवृत्तेः, प्रक्रान्ता नाम प्रवृत्ता इत्यर्थः। प्रवृत्तायाः चित्तवृत्तेः प्रथमः एव हृदयम् आह्लादयति। चित्तवृत्तेः प्रशमः उपशान्तिः उपशमनम् एव रसाद्यपेक्षया चित्तम् आह्लादयति। भावाभासाद्यपेक्षया भिन्नरूपेण आह्लादयति। चित्तवृत्तेः प्रशमः तदेव भावाभास भावोदय भावशान्तिः शमनमेव आह्लादकं तत् किञ्चित् विलक्षणम्। अत एव असौ पृथक् गणितः अस्ति, पृथक् तस्य स्वीकारः दृश्यते। भावशान्तिः रसः एव किञ्चित् वैलक्षण्यम् अनुभूयते। रसस्य किञ्चित् वैलक्षण्यम् अत्र अस्ति, शृङ्गारवत् भवति न शृङ्गारः। भावः इत्यपि न, तत्र भावः साम्ये तद् दर्शयति। श्लोके स्पष्टं भवति। श्लोकः अस्ति एकस्मिन् शयने पराङ्मुखतया विदोत्तरं साम्यतोः अन्योन्यस्य हृदि स्थिते जनुनैः संरक्षतोर्गौरवम् दम्पत्योश्चनकैरपाङ्गवलनां विश्रीभवच्चक्षुषोः भिन्नो मानकरि सहास रभसौ व्यावृत्तकण्ठग्रहम्। एकस्मिन् शयने पराङ्मुखतया विदोत्तरं साम्यतोः अन्योन्यस्य हृदि स्थिते जनुनैः संरक्षतोर्गौरवम् दम्पत्योश्चनकैरपाङ्गवलनां विश्रीभवच्चक्षुषोः भिन्नो मानकविसहास रभसव्यावृत्तकण्ठग्रहम् इति कश्चन श्लोकः। श्लोकस्य अर्थः इत्थमस्ति। विदोत्तरं नाम निद्रातः परं, जाग्रदवस्थातः परं, एकस्मिन् शयने एकस्यामेव शय्यायां पराङ्मुखतया भिन्न भिन्न दिशि मुखं स्थापयित्वा इत्यर्थः। पराङ्मुखतया आभिमुख्येन नास्ति, पराङ्मुखतया भिन्न भिन्न दिशि मुख यथा भवति तथा पराङ्मुखतया साम्यतोः नाम सन्तापम् अनुभवतो। साम्यति नाम सन्तापम् अनुभवति, दुःखम् अनुभवति। अन्योन्यस्य हृदि अनुनये स्थिते अपि गौरवं संरक्षतो। दम्पत्योर्मध्ये वस्तुतः अनुनयः सान्त्वनम् अन्तःकरणे अस्ति, तथापि गौरवं संरक्षत। कदाचित् मार्गे गमनकाले किं भवति,
सः सम्भाषणं करोति चेत् अहं सम्भाषणं करोमि, सम्भाषणं करोमि इति इच्छा अस्ति, सः करोति चेत् अहं करोमि इति स्वकीयगौरवं रक्षति। एवमेव एतत् अन्योन्यस्य कृते अनुनयः अस्ति चेदपि गौरवं संरक्षतः दम्पती। तादृशयो दम्पत्योः शरकैः मन्दं मन्दं शनैः शनकैः अपाङ्गवलना मिश्रीभवच्चक्षुषो। अपाङ्गं नाम पार्श्वदृष्टि, वलना नाम पार्श्वतः गमनं। वलना वलनशब्दप्रयोगः वस्तुतः ज्योतिषे अस्ति। वलनं नाम एकत्र वक्रीभवनं वलनम्। एवं वा एवं वलनं ज्योतिषे तत् प्रयुज्यते। यदा चन्द्रग्रहणादिकं वर्ण्यते तदा तदावश्यकं भवति वलनम् इति सिद्धान्तः। अपाङ्गं नाम कटाक्षं पार्श्वदृष्टि। एवं पार्श्वतः अवलोकनं, साक्षात् न अवलोकनं, पार्श्वतः अवलोकनं। केचन तादृशाः सर्वदा अस्मान् साक्षादेव न पश्यति, एवं दृष्ट्वा अपाङ्गदृष्टि। अपाङ्ग वलना नाम वक्रीभवन, पार्श्वदृष्टेः वक्रीभावेन मिश्रीभवच्चक्षुषोः। द्वयोः दम्पत्योः तयोः चक्षुर्द्वयं मिश्रितं जातम्। सा मां पश्यति वा अथवा किं करोति, एकः एवमेव स्थित्वा एवं दृष्टवान् अस्ति, सः किं कुर्यात् दृष्ट्वा सा एवं दृष्टवान्। एककालमेव द्वाभ्यामपि कृतं, ताभ्यां न ज्ञातं। भिन्नभिन्नकाले चेत् भिन्नं, समकाले जातम्। तादृशयोः किं जातं, पत्नो मानकरि। मानः नाम स्वाभिमानः, गौरवं, डिग्निटी। मानरूपकलि, कलि मालिन्यं, कालुष्यं। स्वाभिमानरूप कलिः भग्न, भग्नो जातः। सहास रवसौ व्यावृत्तकण्ठग्रहम् इति विशेषणमेतत्। सहासं नाम किञ्चित् हासपूर्वकं, स्मितपूर्वकं। रवस नाम वेगः, व्यावृत्तकण्ठग्रहं नाम एवं कंठग्रहणं, परस्पर आलिंगनं। दीर्घतया एवं आवरणरूपेण हासपूर्वकं कंठग्रहणं यथा स्यात् तथा मानकलिः भग्नो। अत्र भावशमने अस्माकम् आनन्दः अस्ति। व्यावृत्तकण्ठग्रहो न वस्तुतः आवृत्तम् इत्येव वर्तते। अत्र रवः इति लिखितं, सकारस्य दीर्घत्वम् आवश्यकं छन्दस्य। गुरुमात्रा तत्र स्यात्। तदर्थं किं कृतवान्, आवृत्त इति लिख्यते चेत् तदेव व्यावृत्त इति। एवं एकस्मिन् शयने पराङ्मुखतया साम्यतो भिन्न भिन्न दिशि मुखमस्ति इति कारणात् अन्तः एव सन्तापम् अनुभवतोः दम्पत्योः अन्योन्यस्य हृदि, परस्परस्य हृदि अनुनयः अस्ति चेदपि गौरवं संरक्षतोः
दंपत्योः शनकै मन्दं मन्दम् अपाङ्गवलना मिश्रीभवच्चक्षुषोः अपाङ्गवलना अर्थात् कटाक्षदृष्टिप्रसारेण मिश्रितनेत्रयोः एकीभूतनेत्रयोः हासपूर्वकं यदा कण्ठग्रहणं जातं तदा मानकनिः भग्नो मानकनिः सहास प्रबलौ व्यावृत्तकण्ठग्रहणं क्रियादि विशेषणतया कण्ठग्रहणं चित्रमन्तव्यं क्रियाविशेषः अयं श्लोकः अस्मिन् श्लोके पूर्वं किं वर्णितं स्वाभिमानः वर्णितः मानः इति कश्चित् भावः पञ्चाविभावेषु अन्यतमः भावः तस्य भावस्य किं जातम् उपशमः जातः किं लिखति मानस्य प्रशमः जातः इत्यत्र ईर्षारूढात्मनोः मानस्य प्रशमः ईर्ष्यारूढात्मनः तथा लिखति ईर्ष्या इति किमर्थं लिखति न ज्ञायते ईर्ष्या ईर्ष्या नाम परोत्कर्षे असहिष्णुता कोपः रोषः कोपः तत्र किमस्ति ईर्ष्या रोषात्मनः ईर्ष्या ईर्ष्या नास्ति रोषात्मनः किमस्ति अस्ति वा ईर्ष्या नास्ति ईर्ष्या शब्दस्य भिन्नः कश्चित् अर्थः कदाचित् अस्ति चेत् एवं भवितुमर्हति रोषात्मनः मानः तत् सम्यक् अस्ति रोषात्मनः मानः प्रशमः अत्र यदा एवं प्रशमः जातः सः एव अत्र आह्लादकः एते सर्वे वस्तुतः रसस्य सूक्ष्मप्रकाराः स्थूलतया नानुभूयन्ते सूक्ष्मप्रकाराः अत्यन्तं सूक्ष्मदृष्ट्या तस्य वैलक्षण्यं स्पष्टमनुभूयते सामान्यतः विद्वाने तथा न भवति सत्यं पूर्वं मानः एव वो मानः अन्ते मानप्रशमः न चायं रसादिरर्थः पुत्रत्वे जातः इत्यतो यथा हर्षो जायते रसादिः अर्थः अयं पुत्रत्वे जातः इत्यतः यथा हर्षः भवति तथा न भवति तृतीयः ध्वनिः पुत्रत्वे जातः इत्यादिषु यादृशः हर्षः सम्भवति तथा तु अयं नापि लक्षणः लक्षणयापि रसानुभवः न भवति अपि तु हृदयसंवादबलात् विभावानुभावप्रतीतौ तन्मयीभावेन आस्वाद्यमानः एव रस्यमानदैकप्राणः चित्तस्वभाव सुखादिविलक्षणः स्पष्टमस्ति हृदयसंवादबलात्
हृदय संवादः नाम हृदयस्य सूर्यदलिति दृश्यं कविना यद्वर्ण्यते तत् अस्माकं हृदयस्य दृश्यं भवेत् तदा किं भवति तन्मयीभवनं भवति हृदयसंवादनबलात् विभावानुभावप्रतीतौ तन्मयीभावः कविवर्णिते दृश्ये तन्मयीभावः सम्भवति तेन तन्मयीभावेन आस्वाद्यमानः एव रसः तस्य किं रूपं रस्यमानदैकप्राणता रस्यमानत्वमेव अस्य प्राणः पुनः अयं सिद्धस्वभावसुखादिविलक्षणः हिंदी अर्थकारकं लिखति सिद्धस्वभावसुखादिविलक्षणः सिद्धस्वभाव सुखकारकाः पदार्थाः लोके सुखं यद्यदस्ति तत्सर्वं पूर्वं सिद्धम् अस्माभिः स्वीक्रियते येन केनचित् पूर्वं निर्मितं यत् अस्ति तत् प्राप्यते भोगसामग्री नाम तथा किन्तु रसः पूर्वं निर्मितः न भवति सुप्तस्य स्थायिभावः व्यक्तस्य रसः सुप्तः रसः इति नास्ति एकं खाद्यमपि मुखे अस्तु अथवा बहिः वा अस्तु प्लेट् मध्ये थाल्यां वा अस्तु खाद्यमेव सिद्धस्य खाद्यस्य सेवनं भवति खादनात् पूर्वं सः पदार्थः सिद्धः रसः आस्वादनात् पूर्वं न सिद्धः किमर्थं स्थायिभावः अयं पूर्वं न रसः पूर्वं सिद्धः इति स्वीक्रियते चेत् दोषः कः भवति दोषः कः भवति इति चेत् अयं प्रमाणगम्यः इति सम्भवति अत एव दर्पणकारः लिखितवान् सिद्धेऽर्थे वेददेवमतः यथा दीपः विषयः यदि सिद्धः तादृशं सिद्धं पदार्थं प्रदर्शयति दीपः किन्तु व्यञ्जनावृत्त्या रसः घटप्रदीपन्यासेन ज्ञायते इति वक्तुं न शक्यते किमर्थं दीपस्य सामर्थ्यं सिद्धपदार्थः पुरस्तात् अस्ति चेत् तं प्रदर्शयति तत्र व्यङ्ग्यव्यञ्जकभावः सम्भवति लोके अयं प्रसिद्धः व्यङ्ग्यव्यञ्जकभावः सूर्यः वा अग्निर्वा प्रकाशो वा कश्चन सिद्धं पदार्थं व्यञ्जयति रसः न तादृशः रसः सुप्रकाशरूपः तस्य प्रकाशनं तेनैव क्रियते प्रकाशमानत्वमेव तस्य स्वरूपम् अर्थात् सः यदा प्रकाशते तदा अनुभूयते यदा सः अनुभूयते तदा प्रकाशते किन्तु घटः अस्ति किन्तु न दृश्यते इति अस्ति घटः अस्ति इदानीं कुत्र किन्तु न दृश्यते अत एव अयं सिद्धः नास्ति सिद्धपदार्थः नास्ति सिद्धपदार्थः लौकिकः वेदान्ते प्रतिपादितं यत् ब्रह्म तत्त्वमस्ति तदेव तत्सादृशेन पूर्णतया रसः यदि
घटप्रदीपन्यायेन व्यङ्ग्यः इति उच्यते। घटप्रदीपन्यायेन तदा किं भवति? रसः इदानीं मयि अस्ति किन्तु ज्ञापकं नास्ति, सः इदानीं ज्ञाप्यते इति काव्ये। काव्यतः अहमिदानीं सुखं स्मरामि इति स्यात्, किन्तु सुखं स्वयमेव प्रकाशते। इदानीं प्रतीति अस्तु चेत् प्रतिबन्धक तत्त्वात् न प्रतीयते। यथा ब्रह्मवस्तु सर्वत्र स्थितं ब्रह्मवस्तु कुतो न दृश्यते? दर्शकस्य दृष्टौ प्रतिबन्धकमस्ति। सिद्धपदार्थस्य प्रमाणगम्यते, अतएव अयं न ज्ञेयः इत्युच्यते। ज्ञेयस्य प्रमाणप्रमेय व्यवहारः भवति। यदि रसः ज्ञेयः इति उच्यते तर्हि अहमस्मि इति भवान् कथं ज्ञातवान् इति वदति। प्रत्यक्षप्रमाणं वा अनुमानप्रमाणं वा आप्तवाक्यं वा? पित्रोः वाक्यं यद् आप्तवाक्यं भवति तेन ज्ञातवान्, भवान् कथं ज्ञातवान्? अहमस्मि इत्याकारक अनुभवो ज्ञाप्यः इति स्वीकरोति। अहमस्मि इत्यनुभवः ज्ञाप्यः वा? यदि न्यायप्रियता अस्ति चेत् प्रतीतिः भवति, शीघ्रं स्वीकारबुद्धिः भवेत्। जानीमः किन्तु तत् चिन्तनीयम् एवं किमपि पुनः रसस्य सम्यक् अनुभूतिः सर्वदा एव एतत् कुर्वन्ति खलु। साम्पूला श्रवणं कुर्वन्ति सर्वदा एव मुखं रक्तं भवति। तादृशानां कृते किं क्रियते? आम्रफलं खादति तदा इति खलु पूर्वं खादान्तात् इदानीं खादति, ओ बहु अम्लं बहु अम्लं बहु अम्लं। किमर्थं? जिह्वाय उपरि लेये कथमस्ति बहु अम्लं। अत्यन्ततर्कनिष्ठानां किं भवति? तत् काव्ये अनुभवः एव न लेयर् निर्मितम्। आत्मानुभवाय अनुभूतिम् अहमस्मि वा न वा इति अनुमानं करोमि अनुमेयः रसः। तर्कः कथञ्चिदपि प्रवर्तते, अत एव वृत्त्यनुगृहीतः तर्कः एव स्वीकर्तव्यः इति उक्तं। तदेव कारणं। तर्कः कथञ्चित् प्रवर्तते, अयमेव तर्कस्यालङ्कारो यत् अप्रतिष्ठितत्वं नाम शङ्कराचार्येण। अप्रतिष्ठितत्वमेव तर्कस्य शोभा। अन्यदस्ति तत्र यत्नेन आनन्दोऽप्यर्थः मात्रभिः अन्यथैव उपमास्यते। अभियुक्ततस्तराः ततः अपि बुद्धिमत्तराः तैः अन्यथा एव पुनः प्रतिपाद्यते। एवं बुद्धिमत्ता उत्तरोत्तरं
अपेक्षा समाप्ता इति न बुद्धेः कार्यं यत्र समाप्तं तत्र आध्यात्मिक आरम्भः बुद्धिकार्यमेव परमरूपेण यत्र तिष्ठति तत्र आध्यात्मिक आरम्भः न जातः केवलं कथनमात्रं भवति बुद्धिकार्यानन्तरं बुद्धिः कियत्पर्यन्तं निश्चयपर्यन्तं निश्चयः यस्य न जातः तस्य कार्यप्रवृत्तिः सम्यक् न भवति निश्चये तस्यैव सम्यक् कार्यं भवति भोजनम् इत्थं कर्तव्यम् इति पूर्वं ज्ञानमावश्यकम् दिनादेशं भवान् गच्छति चेत् भोजनम् इत्थं कर्तव्यम् इति पूर्वं ज्ञेयं सर्वं ज्ञेयम् भोजनकाले केवलं ज्ञानचिन्तनेन किमपि न भवति भोजनमपि संस्कारादिप्रक्रियाद्वारा भोजनकार्यं कर्तव्यं भवति एवं बुद्धिकार्यानन्तरम् अनुष्ठानमेव अनुष्ठानकाले पुनः गर्गः उत्पद्यते चेत् निश्चयो न जातः आनन्दादनुभवेत् काव्यार्थस्य ग्रहणपर्यन्तं बुद्धेः एव कार्यम् इति आवश्यकम् सम्यक् ग्रहणानन्तरं बुद्धिः पार्श्वे विरमति यथा माता गृहे प्लेट् मध्ये अन्नं खाद्यं मुखं किमपि स्थापयित्वा पार्श्वे तिष्ठति एकः स्वयं खादति अथवा माता मुखे ग्रासं स्थापयेत् स्वस्य कृते सर्वणादिकं स्वयमेव तत्र पुनः माता हस्ते मुखे करोति मुखे अन्नं स्थापयित्वा चित्रस्यादेवं किं स्थापितवती माता तस्मात् चित्तस्वभावसुखादि विलक्षणः विलक्षणः अयं सदा प्रकाशते तेन तत्र शब्दस्य ध्वननमेव व्यापारः अर्थतः कृतः तस्मादत्र अर्थतः कृतस्य शब्दस्य ध्वननाख्यः व्यापारः अस्ति इति मन्तव्यम् विवाहाद्यर्थोऽपि न पुत्रजन्म फलसन्न्यायेन तां चित्तवृत्तिं जनयति इति जनानातिरिक्तो अर्थः अस्यापि व्यापकारः पुननन्येव विवाहादिः अर्थः सोऽपि पुत्रजन्महर्षन्यायेन चित्तवृत्तिं न जनयति कविवर्णितः अर्थः इदानीं शब्दः अर्थपक्षताचिन्तनं कविवर्णितः अर्थः यः अस्ति सः चित्तवृत्तिं जनयति चित्तवृत्तिं प्रचोदयति किन्तु पुत्रजन्म प्राप्तः हर्षः यः तद्वत् अत एव जननातिरिक्तः अस्य व्यापारः अर्थः जननं नाम उत्पादनम् अर्थे उत्पादनं व्यापारः न रसस्य उत्पादन व्यापारः अर्थे नास्ति जननातिरिक्तः
व्यापारः अर्थस्य नास्ति न जननरूपी व्यापारः अर्थस्य नास्ति जननं नाम उत्पादनम् कस्य अर्थस्य कविवर्णितपदार्थः तस्य अर्थस्य ध्वननम् एव व्यापारः अर्थात् विभावादि अर्थः यः अर्थसामर्थ्याक्षिप्तत्वम् इति ध्वन्यालोके अर्थः कः कविवर्णितः अयमर्थः विभावादिरूपः अर्थः अयम् अर्थः रसं न जनयति किमर्थमिति चेत् लोके कुत्र जन्म यादृशं हर्षं जनयति तथा कविवर्णितपदार्थः रसं न जनयति रसः न उत्पाद्यते सिद्धः नास्तीति कारणादेव नोत्पाद्यते तस्मात् उत्पादनातिरिक्तः विलक्षणः कश्चित् व्यापारः अस्ति तस्य नाम अर्थनिष्ठं गुणः इति वचनकारः अर्थनिष्ठं गुणः अर्थनिष्ठं गुणः सम्यक् उक्तं सम्यगेव चित्तवृत्तिं न जनयति इति कृत्वा जननातिरिक्तः उत्पादनात् भिन्न एव विलक्षणः कश्चित् व्यापारः अर्थस्य अस्ति इति वक्तव्यम् स्वशब्देन यदि उक्तः अयं तदा किं भवति तस्य प्रतीतिः न भवति स्वशब्देन सह न उक्तश्चेदपि प्रतीयते यत्र स्वशब्दप्रयोगः अस्ति शृङ्गारः करुणः हासः इत्यादि स्वशब्दप्रयोगः रसस्य अस्ति तदा तत् शब्दप्रयोगबलात् रसप्रतीतिः न भवति वर्णनबलादेव रसप्रतीतिः शृङ्गारादिना शब्देन अभिराव्यापारवशादेव निवेदितत्वेन तात्पर्यशक्त्या इत्यर्थः तात्पर्यशक्त्या इत्यर्थः तदा किं भवति तथा निवेदितत्वम् अस्ति चेदपि तत् शब्दप्रयोग हेतुतः रसप्रतीतिः न भवति शृङ्गारादिवर्णनप्रसङ्गे शृङ्गारशब्दप्रयोगस्य आवश्यकता नास्ति शृङ्गारादिशब्दप्रयोगं विना एव शृङ्गारप्रसङ्गे शृङ्गारप्रतीतिः कविवर्णनसामर्थ्यादेव दत्तव्यं तादृशं विभावादिवर्णनसामर्थ्यात् दत्तव्यं शृङ्गारशब्दप्रयोगस्य नास्ति आवश्यकता स्वशब्दप्रयोगः नास्ति चेत् रस एव न प्रतीयते इति स्वीक्रियते वा तर्हि शृङ्गारादीनाम् अप्रतीतिप्रसङ्गः ध्वन्यालोके उक्तवान् तदेव गुरुणोक्ते तात्पर्यशक्तिः इति यत्परः शब्दः शब्दार्थः इत्यनेन तात्पर्यम् इति यैः उक्तं तत्तात्पर्यं न तात्पर्यं न गौणीवृत्तिं मीमांसकाः पदार्थानाम् अन्वयकल्पनार्थं तात्पर्यवृत्तिं स्वीकृतवन्तः ते स्वीकृता अग्रे सः तान् खण्डयति तत्रैव अग्रे खण्डयति तत्र
स्वशब्दस्य अन्वय व्यतिरेकौ रस्यमानतासारं रसं प्रति निराकुर्वन् ध्वननस्यैव तावत् दर्शयति न च सर्वत्र न च सर्वत्र तेषां स्वशब्दनिवेदितत्वं ध्वन्यालोके अस्ति। अत्र अन्वयव्यतिरेकौ दर्शयित्वा सः तेषां पक्षं निराकरोति। स्वशब्दस्य प्रयोगे सति शृङ्गारादयः प्रदीयन्ते तत्सत्त्वेन सत्त्वं स्वशब्दप्रयोगाभावे न प्रदीयन्ते तदभावे तदभावः। अन्वयः व्यतिरेकः एतद्द्वौ अपि रस्यमानता प्राणः रसः यः अस्ति तस्य पुरस्तात् न घटते न सम्भवति। स्वशब्दप्रयोगः अस्ति चेदपि सः कविवर्णरूपभिन्नसामर्थ्यादेव प्रतीयते। स्वशब्दप्रयोगः नास्ति चेदपि तदिदानीं श्लोकेन दर्शयति। यथा भट्टेन्दुराजः भट्टेन्दुराजस्य यद्विश्रम्य विलोचितेषु बहुतो नित्येवन्नि रोचने यद्गात्राणि दरिद्रति प्रतिदिनं गुणाब्धिनी आलवत् दूर्वाकाण्ड विडिम्बकस्य निबिडो यत्पाण्डिमा गण्डयोः कृष्णे यूनितयौवनात् वनिता एषैव वेषः। यद्विश्रम्य विलोकितेषु बहुशो नित्येमन्नि लोचने यद्गात्राणि दरिद्रति प्रतिदिनं गुणाब्धिनी आलवत् दूर्वाकाण्ड विडम्बकस्य निबिडः यत्पाण्डिमा गण्डयोः कृष्णे यूनितयौवनात् वनिता एषैव वेषः। भट्टेन्दुराजस्य वर्णनं भट्टेन्दुराजकर्मकं वर्णनं न भट्टेन्दुराजकर्तृकं वर्णनं। भट्टेन्दुराजकर्तृकं भट्टेन्दुराकर्मकम् इत्येतत् न्यायशैली न न्यायते। पेटेण्ट् प्रदत्तं नास्ति तेषां। नवीनन्यायोदयात् पूर्वमेव सा शैली शास्त्रग्रन्थे भवति। विश्रम्य विलोकितां नाम कुत्र तत्र तूष्णीं स्थित्वा दर्शनानि विलोकितम् अवलोकनं विलोकितेषु अवलोकनेषु बहुशः निस्तेमनी रोचते। बाहुल्येन निस्तेमनी नाम चञ्चले स्थेम नाम स्थिरं यः स्थिरः निस्तेमनी स्थैर्यरहिते लोचने चञ्चले विलोकितेषु चञ्चलेने पुनः प्रतिदिनं लूनाब्धिनी नालवत् यद् गात्राणि दरिद्र। लूनं नाम चिह्नं, अब्धिनी नाम नलिनी कमलिनी कमलस्य सत्यं भवति। तस्य नालं नाम तस्य काण्डभागः। अब्जं यदात्माभिः तस्य कर्त्यते एव सिद्ध्यते ततः परं तत् नश्यते। लून अब्धिनी नालवत् प्रतिदिनं यत् गात्राणि दरिद्रति नाम कृषि भवन्ति दरिद्राति दरिद्रता दरिद्रति बहुवचनेव प्रयोगः। गात्राणि नाम देव अस्य अङ्गानि क्षीयन्ते यद्गात्राणि। लून अब्धिनी नालवत् यस्य अङ्गानि यासाम् अङ्गानि क्षीयन्ते। पुनः पूर्वाकाण्ड विडम्बकश्च पाण्डिमा गण्डयो पाण्डिमा
पाण्डिनमा नाम श्वेतवर्णः दूर्वा काण्डम् दूर्वा भवति खलु दूर्वा तत् घर्मकाले किञ्चित् तत्र वैशिष्ट्यं भवद्भिः दृष्टं स्यात् दूर्वाकाण्डं दूर्वाकाण्ड विडम्बकः दूर्वाकाण्डस्यापि विडम्बनकर्ता अर्थात् तन्निवारयिता तन्निराकर्ता तत्सुखयिता भवतः श्वेतवर्णः क्व मम श्वेतवर्णस्य पुरस्तात् दूर्वाकाण्डस्य विडम्बकः निन्दकः निबिडः अत्यन्तं गाढः गण्डयोः गण्डः नाम कपोलस्थः गण्डयोः पाण्डिमा गण्ड इति वस्तुतः ग्राम्यप्रयोगः इति साहित्यशास्त्रे किन्तु गोपिकास्त्रियं गण्डयोः यत् पाण्डिमा गण्डयोः पाण्डिमा श्वेतवर्णः अर्थात् विरहपीडितानां स्त्रीणां कपोलस्थले श्वेतवर्णः उत्पद्यते चिन्तया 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 वैशिष्ट्यो मनश्शास्त्रादितोऽत्र चिन्तामग्नः यदा भवति किन्तु तत्र वैशिष्ट्यं भवति वियोगे गौडनारीणां यो गण्डतलपाण्डिमा कुलयानन्दे गौडनारीणां पाण्डिमा यो गण्डतलपाण्डिमा तदेव पाण्डिमा पाण्डुवर्णः नाम श्वेतवर्णः पाण्डिमा नाम श्वेतवर्णः पाण्डुः श्वेतवर्ण पदार्थोऽपि भवति किन्तु पाण्डिमा न श्वेतिमा रक्तिमा इमनिच् प्रत्ययः इत्युक्ते इमनिच् कृष्णे यूनि नाम युवके तरुणे कृष्णे सति सयौवनासु वनितासु एतैव वेद यौवनवतीषु वनितासु महिलासु एषा एव वेद इतस्ततः दर्शनम् एकत्र कृतविपूर्णं कृत्वा बहु अवलोकनं क्रियते कृष्णः कुत्र वेणु मुनिः श्रूयते वा कुतः श्रूयते इत्यादि अवलोकनं पुनः कृष्णः न प्राप्यते इति कारणात् यूनां नालवत् अङ्गानि धरिष्यति कृषिः भवति विरहकारणादेव पुनः गण्डतलपाण्डिमा कृष्णे यूनि सयौवनासु वनितासु एकैव वेदम् ये वर्णय प्राचीनाः शब्दप्रयोगशैली अत्यन्तं विलक्षणा अत्यन्तं सुन्दरशैली संस्कृतशब्दप्रयोगशैली अत्र किं जातमस्ति इत्यत्र अनुभाव विभाव अवबोधोत्तरम् एव अनुभावः विभावः एतयोः बोधात् परम् एव तन्मयीभवनम् स्यात् तन्मयीभवनं पूर्वं कविवर्णितस्य अर्थस्य बोधः परं तत्र एकाग्रता तद्युक्त्या किं भवति तद् विभावानुभावोचित चित्तवृत्ति वासनानुरञ्जित स्वसंविदानंद सर्वना गोचरः अर्थः रहात्मा पुरस्येव तद् विभावानुभाव उचित चित्तवृत्ति तद्वृत्ति वासना अनुरञ्जितः स्वसंविदानंद अर्थात् चित्तवृत्ति वासना उपहित चित्तवृत्ति वासनोपाधिक चित्तवृत्ति वासना आवृत
स्वसंविदानंद स्व आत्मानंद रसरूपी स्फुरति एव। रति वर्ण्यते चेत् तद् रति अवच्छिन्नः आत्मानंद एव अनुभूयते। रत्यवच्छिन्नः आत्मानंद, करुणस्थले शोकावच्छिन्नः आनंद, हासस्थले हासावच्छिन्नः आनंद। वर्णितः अर्थः यथापि तादृश चित्तवृत्तिः भवति। उचितशब्दप्रयोगं करोति। तद् विभावानुभावोचित चित्तवृत्ति वासना अनुरञ्जितं नाम वासना उपहितम्। अनुरञ्जनम्, अनुरागः, रञ्जनं, रागः इत्यादि प्रयोगः साहित्ये योगे उपरागः, उपरागशब्दप्रयोगः। उपरागः उपाधीकरणम्। आनंद सर्वनागोचरः, आनंद आस्वाद रूप व्यापार गोचरः अर्थः कः? रसात्मा स्फुरति एव। अभिलाष, चिंता, औत्सुक्य, निद्रा, धृति, ग्लानि, आलस्य, श्रम, स्मृति, वितर्कादि शब्दाभावे अपि संचारी भावादीनां शब्द प्रयोगः न कृतः। विभाव अनुभाव संचारी संयोगात् रस निष्पत्तिः इत्यस्ति। संचारी भावाः अत्र प्रतीयन्ते किन्तु तेषां शब्दाः न सन्ति। तत्प्रतिपादकाः औद्यासः त्रयस्त्रिंशत् संचारी भावेषु एते अंतर्भवन्ति। अभिलाषः इच्छा, कृष्णं प्रति इच्छा, औत्सुक्यम् उत्सुकता, निद्रा, धृति, ग्लानि, श्रमः, तासां सर्वमपि अस्ति अत्र वस्तुतः सर्वं प्रतीयते आस्वादनकाले। किन्तु तेषां वाचकाः शब्दाः न, शब्दाभावेपि तेषां किमर्थं तथा जातं? कविना वर्णितः विभावानुभावरूप अर्थाय स एव तादृशः, तस्य सामर्थ्येन एवं विद्यते, तदभावेपि तत्प्रति एवं वादी देवर्षौ पार्श्वे रथोमुखी लीला कमलपत्राणि गणयामास पार्वती। लज्जा पुनः स्वसम्मति पार्वत्याः शिवपार्वत्योः प्रणयः सिद्धः, किन्तु गृहे न जानन्ति जनाः। उच्यते चेत् तिरस्कारः अपि स्यात् कदाचित्। तस्मात् किञ्चित् कालपर्यन्तं सापि तूष्णीं कृतवती, शिवः अपि तूष्णीं। ततः परं शिवः किं कृतवान्? सप्तर्षि दूतरूपेण प्रेषितः। कुत्र? पार्वत्याः गृहं प्रति। मत्कृते सा कन्या देया इति पार्वत्याः पिता युष्माभिः प्रार्थनीयः, अनुनेतव्यः, सान्त्वनीयः। तत्परतया गच्छति। तत्र अत्रिमहर्षिः भाषते। अत्रिमहर्षेः भाषणानन्तरम् अत्रिमहर्षिः किं भाषते इत्युक्ते ईश्वरः ब्रह्मरूपे अस्ति, जगत्कर्ता सृष्टिकर्ता, तादृशाय तव कन्या दीयते चेत् बहु सम्यक् इत्यादिकं कथयति। पितुः पार्श्वे एव पार्वती अपि आसीत्। तदा कालिदासः कथयति, एवं वादी देवर्षौ, देवर्षि अत्रिमहर्षिः एवं कथयति सति अत्रिमहर्षौ इत्थं वदति सति पार्श्वे पितुः अधोमुखी लीला कमलपत्राणि गणयामास पार्वती।
लीलाकमलपत्राणि क्रीडार्थं स्वीकृतं पद्मं यदस्ति तस्य पद्मस्य 1 2 3 1 2 तत् पत्राणि पुनः 1 2 किमर्थं सा करोति कालिदासः तावदेव वर्णयति अधः मुखं कृत्वा कमलपत्राणि गणयामः केचन बालकाः सन्ति किञ्चित् बुद्धिमन्तः कार्पेट् तिष्ठन्ति चित्रादयः कथयन्ति अयं बालकः तथा क्रीडति एवं क्रीडति तथा करोति चेत् तस्य हस्ते किमपि अस्ति चेत् एवं करोति कार्पेट् सा तत्र स्वसम्मतिं सूचयति एवमेव अत्र लज्जा सम्मतिः शब्दतः न उक्तः शब्दस्य प्रयोगाभावेन प्रति अग्रे कश्चन श्लोकः भो रमणीय कस्य श्लोकः इति न ज्ञायते याते द्वारवती तदा मधुरिपौ सप्तस्य जंसानतां कालिन्दी तदरूढवल्गुलताम् आलिङ्ग्य प्रोत्कर्षया तद्गीतं गुरुबाष्पगद्गदतारस्वरं राधय ीनान्तर्जलकारे जलशरैरपुष्टं पूजितम् तत् डॉक्टर के कृष्णमूर्ति सः अयं प्रायः वदेन्दुराजस्य एव श्लोकः वदति न